महोदय कृपया एक हास्यकणिकां वदतु महोदय। ओह, अद्य हास्यकणिकां श्रोतुम् इच्छा अस्ति वा? आं महोदय। अस्तु, एकां हास्यकणिकां वदामि। एकं गृहं, गृहे पिता लघुपुत्रः अपि अस्ति। पुत्रः बहु चटुलः, बहु पीडयति। आपणं गच्छति, पिता अनुसरणं करोति। क्रीडाङ्गणं गच्छति, पुत्रः अनुसरणं करोति। परन्तु तस्मिन् दिने पिता वदति, अद्य अहं शालां गच्छामि, भवान् न आगच्छतु। तदा बालकः वदति, आगच्छामि आगच्छामि, बहु हठं करोति। अस्तु आगच्छतु, परन्तु अद्य पर्यवेक्षकः आगमिष्यति अस्माकं विद्यालयं। पर्यवेक्षकस्य नासिकाविषये भवान् किमपि न वदतु इति वदति। बालकः, अस्तु पितः, अहं तथैव करोमि, अहं नासिकाविषये किमपि न वदामि इति वदति। अस्तु, अद्य भवान् उत्तमः बालकः अस्ति, आगच्छतु इति विद्यालयं नयति। मौनेन बालकः उपविशति, उत्तमः बालकः इति सर्वे चिन्तयन्ति। तदा पर्यवेक्षकः अन्तः प्रविशति। बालकः पर्यवेक्षकस्य मुखं पश्यति। पाप, पर्यवेक्षकस्य नासिका कर्तिता अस्ति। तदा बालकः वदति, ए पितः पितः, भवान् नासिकाविषये न वदतु इति उक्तवान्, परन्तु तस्य नासिका एव नास्ति इति बालकः वदति। छे, पाप, शिक्षकस्य बहु कष्टमागतं, सः किं करोति? अनन्तरं गृहमागत्य पुनः शिक्षणं ददाति। कथमस्ति भोः? बहु सम्यक् अस्ति महोदय, धन्यवादः। समीचीनं।